श्री शिव अभिषेक मन्त्राः। ॐ पयः पृथिव्यां पय ओषधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तो मह्यां मा कामधेनुसमुद्भूतं सर्वेषां जीवनं परं पावनं यज्ञहेतुश्च पयः स्नानाय गृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ दधिक्राब्णो अकारिखं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखा करत्प्रण आयुगुं खितारिखत पयसस्तु समुद्भूतं मधुराम्लं शशिप्रभं दध्यानीतं मया देव स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ घृतं मिमिक्षे घृतमस्य जो निर्घृते श्रितो घृतं वस्य धाम अनुख्वधमावह मादयस्व स्वाहा कृतं वृषभवक्षि हव्यां मा नवनीतसमुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ मधुवातारितायते मधुशरन्ति सिन्धवः माध्वीर्णः सन्तोषधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमा अस्तु सोर्जः माध्वीर्गावो भवन्तु नः। पुष्परेणुसमुत्पन्नं सुस्वादु मधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ अपागुं रसमुद्वयसगुं सोर्जे सन्तगुं समाहितं अपागुं रसस्य जोरसस्तम्बो गृह्णाम्युतममुपयामगृहीतो सेन्द्राय त्वा जुष्टं गृह्णाम्येखते जोनिरिन्द्राय त्वा जुष्टतमं इक्षुसारसमुद्भूतां शर्करां पुष्टिदां शुभां मलापहारिकां दिव्यां स्नानार्थं प्रतिगृह्यतां। भगवते श्री साम्ब सदा शिवाय नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरिता पयोदधिघृतं चैव मधु च शर्करान्वितं। पञ्चामृतं मयानीतं स्नानार्थं प्रतिगृह्यतां। भगवते श्रीसाम्ब सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ अगुंशोनाते अगुंशोः पृच्यतां परोखापरोः गन्धस्ते सोममवतो मदाय रसो अच्युतः। मलयाचलसम्भूता चन्दनेन विमिश्रितम् इदं गन्धोदकस्नानं कुङ्कुमाक्तं नु गृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रा नभो रूपाः पार्जन्याः। शुद्धं यत्सलिलं दिव्यं गङ्गाजलसमं स्मृतं समर्पितं मया भक्त्या शुद्धस्नानाय गृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ नमस्ते रुद्रमन्यव उतोतैखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु मा हिगुंसीः पुरुखञ्जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि। जथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रोः सोमङ्गलः। जे चैन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेड ईमहि असौजो वसर्पतिनीलग्रीवो विलोहितः। उतैनङ्गोपा अदृश्रन्नदृश्रन् नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्त्वानो हन्तेभ्यो करन् नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम्म जाश्च ते हस्त इखवः पराता भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवाङ् उत अनेशन्नस्य जा इखव आभूरस्य निखङ्गधिः। जाते हेतिर्मेढुष्टमहस्ते बभूवते धनोः तयास्मान् विश्वतस्त्वमयक्ष्म्या परिभुजा परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः। अथो ज इखुधिस्तवारे अस्मिन्निधेहि तम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः। सोमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे। ॐ भगवते श्री साम्ब सदा शिवाय नमः। महाभिषेकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ प्रदिशः शान्तो मह्यां मा कामधेनुसमुद्भूतं सर्वेषां जीवनं परं पावनं यज्ञहेतुश्च पयः स्नानाय गृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ दधिक्राब्णो अकारिखं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखा करत्प्रण आयुगुं खितारिखत। पयसस्तु समुद्भूतं मधुराम्लं शशिप्रभं दध्यानीतं मया देव स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ घृतं मिमिक्षे घृतमस्य जो निर्घृते श्रितो घृतं वस्य धाम अनुख्वधमा वह मादयस्व स्वाहा कृतं वृषभवक्षि हव्यां मा नवनीतसमुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ मधुवातारितायते मधुशरन्ति सिन्धवः माध्वीर्नः सन्तोखधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमा अस्तु सोर्जः माध्वीर्गावो भवन्तु नः। पुष्परेणुसमुत्पन्नं सुस्वादु मधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ अपागुं रसमुद्वयसगुं सोर्जे सन्तगुं समाहितं अपागुं रसस्य जोरसस्तम्बो गृह्णाम्युतममुपयामगृहीतो सेन्द्राय त्वा जुष्टं गृह्णाम्येखते जोनिरिन्द्राय त्वा जुष्टतमम्। इक्षुसारसमुद्भूतां शर्करां पुष्टिदां शुभां मलापहारिकां दिव्यां स्नानार्थं प्रतिगृह्यतां। भगवते श्री साम्ब सदा शिवाय नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरिता। पयोदधिघृतं चैव मधु च शर्करान्वितं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यतां। भगवते श्री साम्ब सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ अगुंशोनाते अगुंशोः पृच्यतां परुखापरोः गन्धस्ते सोममवतो मदाय रसो अच्युतः। मलयाचलसम्भूता चन्दनेन विमिश्रितम् इदं गन्धोदकस्नानं कुङ्कुमाक्तं नु गृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रा नभो रूपाः पार्जन्याः। शुद्धं यत्सलिलं दिव्यं गङ्गाजलसमं स्मृतं समर्पितं मया भक्त्या शुद्धस्नानाय गृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ नमस्ते रुद्रमन्यव उतोतैखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः। जामिखुङ्गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु मा हिगुंसीः पुरुखञ्जगता शिवेन वचसा त्वा गिरिशाच्छा वदामसि। जथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रोः सोमङ्गलः जे चैन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेड ईमहि असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन् नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्त्वानो हन्तेभ्यो करन् नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम्म जाश्च ते हस्त इखवः। पराता भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवाङ् उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूवते धनोः तयास्मान् विश्वतस्त्वमयक्ष्म्या परिभुजा परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः। अथो ज इखुधिस्तवारे अस्मिन्निधेहि ताम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सोमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानोवधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे। ॐ भगवते श्री साम्ब सदा शिवाय नमः। महाभिषेकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ सदाशिवार्पणमस्तु। वृषभवक्षि हव्यां नवनीतसमुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ मधुवातारितायते मधुशरन्ति सिन्धवः माध्वीर्नः सन्तोखधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमा अस्तु सोर्जः माध्वीर्गावो भवन्तु नः। पुष्परेणुसमुत्पन्नं सुस्वादु मधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ अपागुं रसमुद्वयसगुं सोर्जे सन्तगुं समाहितं अपागुं रसस्य जोरसस्तम्बो गृह्णाम्युतममुपयाम गृहीतो सेन्द्राय त्वा जुष्टं गृह्णाम्येखते जोनिरिन्द्राय त्वा जुष्टतमम्। इक्षुसारसमुद्भूतां शर्करां पुष्टिदां शुभां मलापहारिकां दिव्यां स्नानार्थं प्रतिगृह्यतां। भगवते श्री साम्ब सदा शिवाय नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरिता। पयोदधिघृतं चैव मधु च शर्करान्वितं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ अगुंशोनाते अगुंशोः पृच्यतां परुखापरोः गन्धस्ते सोममवतो मदाय रसो अच्युतः। मलयाचलसम्भूता चन्दनेन विमिश्रितम् इदं गन्धोदकस्नानं कुङ्कुमाक्तं नु गृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रा नभो रूपाः पार्जन्याः। शुद्धं यत्सलिलं दिव्यं गङ्गाजलसमं स्मृतं समर्पितं मया भक्त्या शुद्धस्नानाय गृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। शुद्धो।